ओम नमः श्री विष्णुर्विष्णुर्विष्णुः बटुमन्त्रस्य ब्रह्म ऋषि गायत्री छन्दः। ओम बटुदेवताभ्यो नमः। ओम ह्रीं क्लीं बटुकाय नमः। बटुग्रहण विनियोगः। नागेश गोत्र नाटा कौन बोलो गिरिधारी। गंगे च जमुना च गोदावरी सरस्वती नर्मदे सिन्धु कावेरी संजीवः। ओम अपवित्रं पवित्रवाः पापहं पापकर्माणि पापात्मं पापसंभवः त्राहि पुण्डरीकाक्ष सर्वदेवताभ्यो नमः। ओम गंगे च जमुना च गोदावरी सरस्वती नर्मदे सिन्धु कावेरी संजीवः। कुरुक्षेत्रे एतानि च एतानि पुण्यतीर्थानि संकल्पकाले भवन्त्यः। ओम नमः श्री विष्णु विष्णु विष्णु। शुक्लां परं धरं विष्णु सस्य चतुर्भुजं।